अस्य श्री बुद्धकवचस्तोत्रमन्त्रस्य कस्य अनुष्टुप्छन्दः बुद्धो देवता बुद्धप्रीत्यज्यं जपे विनियोगः अथ बुद्धकवचं बुद्धस्तु पुस्तकधरः कुङ्कुमस्समद्युतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिञ्च पातु मे सौम्यः नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु धिक्कं विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजौ पुस्तकभूषणः वक्षः पातु हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मद्यं पातु खगेश्वरः जानिरुहिणे येच्छा पातु जङ्गे अखिलप्रदः पादो मे बोधनः पातु पातु सौम्यो अखिलं वपुः फलश्रुतिः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यसुभदं पुत्रपौत्रप्रवर्धनं यः पटेक्षूण्याद्व्यापि सर्वत्रा विजीभवेत् इति श्रीब्रह्मवैवर्तपुराणे बुधकवचं सम्पूर्णम्